ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే ద్వాదశం దశకం వరాహావతారः వర్ణనం. स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीम् असमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं गतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुः उत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तदाविधम् उदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सह सूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जिथ घोरघोरं तं ते निनादम् उपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिथ त्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वं दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां जटितिकूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधाम् अदधाः सलीलम् अभ्युद्धरन्नथ धरां दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात्. ओं श्री हरये नमः. अथ श्रीमन्नारायणीये द्वादशं दशकं समाप्तम्.